शिवाय नमस्कार विशेष मध्ये श्रवण कृत आहत शिवस्तुति भवाय चंद्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलं वृषारूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतयेतुव्यं गौरीकान्ताय मङ्गलं भस्मद्दुलितदेहाय व्यालयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मङ्गलं सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलं मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय सुशान्ताय त्रिलोकेशाय मङ्गलं गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुरग्नाय वामदेवाय मङ्गलं सद्युजाताय शर्वाय दिव्यज्ञानप्रदायिने ईशनाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलं सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मङ्गलं मङ्गलाष्टकमेतद्वै शम्भोर्यः केतयेद्दिने तस्य मृत्युभयन्नास्ति रोगपीडाभयं तथा